ब्राजिलस्य राष्ट्रपतिः जायर बोल्सोनारोः प्रधानमन्त्री श्री मोदी च करिष्यतः द्विपाक्षिकं सम्भाषणमद्य। देशद्वयमध्ये भविष्यन्ति भूरिसन्धयः। एषमो गणतन्त्रदिवसे मुख्यातिथिरस्ति ब्राजिलः राष्ट्रपतिः। कोरोना विषाणु यूरोपं सम्प्राप्तः। फ्रांसे त्रयो जनाः संक्रमितः। अमेरिकायामपि प्राप्तः विषाणुग्रस्तो जनः। नेपाले अपि एको जनो विषाणुना संक्रमितः। जम्मू कश्मीरे केन्द्रीयमन्त्रिभिः नेकाः विकासपरियोजनाः प्रारब्धाः। जनप्रतिनिधिभिः क्षेत्रस्य समुन्नतमे प्रतिबद्धता साम्रेडिता। प्रधानमन्त्रिणा गणतन्त्रदिवससमारोहे भागं भजमाने युवकैः सैन्यभटैः कलाकारैश्च साकं सम्भाषितम्। प्रधानमन्त्रिणा राष्ट्रियबालपुरस्कारविजेतृभिः सममपि सम्भाषितम्। ऑकलैंड प्रांगणे क्रीडिते प्रथमे 20-20 द्वन्द्वे भारतेन न्यूजीलैंड दलं पराभूतम्। श्रेयस अय्यरः स्पर्धापुरुषः घोषितः। अभिवादे, अहमस्मि राजीव सेठी। स्वागतमत्र भवतां भवतीनाञ्च डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य ब्राजिलस्य राष्ट्रपतिना बोल्सोनारो इत्यमुना साकं द्विपाक्षिकं सम्भाषणं करिष्यति। सम्भाषणानन्तरं भूरिसहमतिपत्रेषु हस्ताक्षराणि भविष्यन्ति इति सम्भाव्यते। राष्ट्रपति रामनाथ कोविन्दः तस्य सम्माने रात्रिभोजस्यापि आयोजनं करिष्यति। राष्ट्रपतिना बोल्सोनारो इत्यमुना सार्धम् अष्टमन्त्रिणः, ब्राजिलस्य चत्वारः सांसदाः, वरिष्ठाधिकारिणश्च, वाणिज्यिकप्रतिनिधिमण्डलीयसदस्याश्च सहभूताः सन्ति। गणतन्त्रदिवससमारोहे तृतीयवारं ब्राजिलराष्ट्रपति मुख्यातिथिरूपेण समायाति। ब्राजिलभारतयो मध्ये द्विपाक्षिकसम्बन्धाः भव्यां पूर्णाः सन्ति। उभयो देशयोर्मध्ये वर्तमानव्यापार 20-20 कोट्यधिक-$8 अर्बुद प्रायो वर्तते। राष्ट्रपति रामनाथ कोविन्दः 71वें गणतन्त्रदिवसस्य पूर्वसन्ध्यायाम् अद्य राष्ट्रं सम्बोधयिष्यति। सम्बोधनम् आकाशवाण्याः राष्ट्रियप्रसारणसञ्जालेषु सर्वकेन्द्रतः सायं 7 वादनतः प्रसारयिष्यते। दूरदर्शनस्य सकलकेन्द्रतः अस्य प्रसारणं भविष्यति। हिन्द्यां सम्बोधनानन्तरं सद्य आङ्ग्लभाषायाम् अस्य प्रसारणं करिष्यते। तदनन्तरं क्षेत्रीयभाषासु अपि प्रसारणं भविष्यति। प्रधानमन्त्रिणा गणतन्त्रदिवसीयपथप्रयाणसमारोहे भागं भजितुकामाः युवकाः प्रोदीरिताः यत् ते भारतस्य श्रेष्ठतायाः एकापरा शक्तिः अस्य भौगोलिकसामाजिकवैविध्येषु वर्तते। श्रीमोदिना भणितं यत् वयम् एकं भारतं श्रेष्ठभारतमिति इत्यस्य उल्लेखं कुर्म तदा अस्माभिः इदमपि स्मरणीयं यत् वस्तुतः भारतम् अस्ति किम्। अमुना उक्तं यत् भारतं जीवितपरम्पराणां विचाराणां संस्काराणां विस्तारो वर्तते। न्यू इण्डिया इति नवभारतस्य परिकल्पना एतासाम् आकाङ्क्षाणां पूरणम् आवश्यकम् अस्ति। राष्ट्रियमतदातृदिवसः अद्य आमान्यते। अस्य वर्षस्य मुख्यविषयो अस्ति सुदृढलोकतन्त्राय नैर्वाचनिकसाक्षरता। राष्ट्रियमतदातृदिवसस्य मुख्योद्देश्यः नवमतदातॄणां प्रोत्साहनम् अस्ति। अस्य मुख्यप्रयोजनं निर्वाचनप्रक्रियायां मतदातॄणां सहभागितां प्रवर्धनाय वर्तते। प्रकरणेऽस्मिन् विभिन्नेषु स्थलेषु आयोजितकार्यक्रमेषु नवमतदातृः छायाचित्रसहितं निर्वाचनपत्रं प्रदीयते। देहल्यां विधानसभानिर्वाचनप्रक्रियानुगतं दिल्लीमुख्यनिर्वाचनाधिकारी आकर्षकसंवादैः जागरूकता कार्यक्रमान् प्रचालयति, येन मतदातृप्रतिशतः वृद्धिः अपि जायते। दिल्लीविधानसभानिर्वाचने आहत्य 68-68% प्रत्याशिनां भाग्यनिर्णयं भविष्यति। सर्वाधिकप्रत्याशिनः नवदेहल्यां निर्वाचनक्षेत्रे वर्तते, यतः मुख्यमन्त्री अरविन्द केजरीवालः आम् आदमी पार्टी इत्यस्य प्रत्याशी वर्तते। तत्रैव अतिशयन्यूनप्रत्याशिनः पटेलनगरे अस्ति। केन्द्रीयगृहमन्त्री भाजपावरिष्ठनेता अमितशाहः अद्य दिल्ल्यां नैर्वाचनिकप्रचाराभियानं करिष्यति। अमितशाहः अद्य दुर्गाचतुष्पथे वीतिसभया सह नैकसभाः सम्बोधयिष्यति। भाजपाराष्ट्रियाध्यक्षः जेपी नड्डा अद्य
दिल्ल्या पंजाबी भागे एकां सभां संबोधयिष्यति। तत्रैव यः केन्द्रीय गृहमन्त्रिणा अमित शाहेन दिल्ल्या यमुना विहारे दलस्य कार्यकर्तृगृहे रात्रिभोजः विहितः। तेन सह भाजपा प्रदेशाध्यक्ष मनोज तिवारी अपि समुपस्थितः आसीत्। बहुजन समाज पार्टी दलेन दिल्ली विधानसभा निर्वाचनाय प्रमुख प्रचारकाणां सूची अपि प्रकाशिता। केन्द्रीय मन्त्रिणां जम्मू कश्मीर यात्रायाः सप्तमे अहनि केन्द्रीय मानव संसाधन विकास मंत्री रमेश पोखरियाल निशंकः श्रीनगरे समायोजिते द्विदिवसीय ओरिएंटेशन इति व्यवस्थापन कार्यक्रमे सहभागम अकरोत्। अत्रावसरे अमुना श्रीनगरे पंचविंशति स्मार्ट इत्याख्या कुशल विद्यालयः कश्मीरे च शिक्षा विभागीय परियोजनाः समुद्घाटितः। अभियानस्य सप्तमे अन्तिमे च दिने शुक्रवासरे नेके केन्द्रीयमन्त्रिणः पृथक् पृथक् क्षेत्रेषु सम्प्राप्य जनैः समं सम्भाषणम् आचरितवन्तः। रविशङ्करप्रसादः प्रदेशस्य निजयात्राया द्वितीयदिने सर्वाधिका आतङ्कदुष्प्रभाविते सोपोरक्षेत्रे अवर्तत। अन्ताराष्ट्रियमुद्राकोशस्य प्रमुखया क्रिस्टालिना जार्जिवा इत्यमुना शुक्रवासरे प्रोदीरितं यत् भारते आर्थिकमान्द्यम् अस्थायि वर्तते। अमुना उक्तं आगामिसमये तत्र परिष्कारः आशास्यते। जार्जिवा एषमो विश्व आर्थिकमञ्चे प्रोक्तवती यत् एकोनविंशत्युत्तरद्विसहस्रतमे वर्षे अक्टूबर् मासे यदा अन्ताराष्ट्रियमुद्राकोशेन वैश्विक आर्थिकपरिदृश्यस्य घोषणा विहिता आसीत् तदानीन्तनसमयस्य अपेक्षया सम्प्रति विश्वस्थितिः समीचीना वर्तते। अमुना प्रतिपादितं यत् सकारात्मकवातावरणं विनिर्मातुम् अमेरिकाचीनयोः मध्ये प्रथमस्तरीयव्यापारिकसहमत्यं प्रमुखकारकत्वेन वर्तते। अनेन विश्व अर्थव्यवस्थायां प्रवर्तमानव्यापारिक आपीडे न्यूनता आयाता अस्ति। एतदतिरिच्य करकवनमपि परिवेशस्य सकारात्मकता विधाने प्रमुखां भूमिकां निर्वहति। स्वास्थ्यमन्त्रालयेन प्रतिपादितं यत् षण्णवति विमानैः समागतानां चतुश्चत्वारिंशत् अष्टशताधिकविंशतिसहस्रयात्रिणां कोरोनाविषाणोः लक्षणस्य परीक्षणं कृतं। साम्प्रतं यावत् कोरोनो विषाणोः एकमपि प्रकरणं नैव प्रकटितं तथापि जनत्रयं निरीक्षणे स्थापितमस्ति। अमेरिकायाः राष्ट्रपति डोनाल्ड् ट्रम्पः मेक्सिको कनाडा देशाभ्यां सह नूतन उत्तर अमेरिकीयव्यापारिकसहमत्ये आगामिसप्ताहे बुधवासरे हस्ताक्षरं करिष्यति। अमेरिका मेक्सिको कनाडा देशैः भूरिवर्षाणां सम्भाषणानन्तरम् इदं सहमत्यं विहितं यद्धि चतुर्नवत्युत्तर एकोनविंशतिशततमे वर्षे सञ्जातसहमत्यस्य स्थानम् अधिग्रहीष्यति। पूर्वी तुर्की देशे चिररात्रौ आगते 8.6 मिता तीव्रतायाः भूकम्पेन 14 जनाः कालकवलिता जाताः। स्थानीयसञ्चारप्रक्रमानुसारं भूकम्पस्य तीव्रतामापनयन्त्रेण 8.6 मिता अङ्किता। भूकम्पस्य कम्पनम् अत्यधिकवेगेन आसीत् येन नेकानि भवनानि ध्वंसितानि। सुरक्षाबलैः सुरक्षोद्धारकार्याणि आरम्भितानि। मृतकानां संख्या इतोपि वृद्धिः भवितुं शक्नोति। तत्रैव पूर्वी एलाजिक् प्रान्तस्य सिविरिसि क्षेत्रे भूकम्पस्य कम्पम् अनुभूतम्। अधिकारिभिः उक्तं भूकम्पकारणात् शताधिकाः जनाः आहताः जाताः। श्रेयस् अय्यरस्य केएल् राहुलस्य उत्कृष्टक्रीडनेन भारतेन 25-20 स्पर्धाश्रृङ्खलायाः प्रथमे द्वन्द्वे न्यूजीलैंडदलं 6 क्रीडकानां सुरक्षापूर्वकं पराभूतं। न्यूजीलैंडदलेन उपस्थापितं 74 धावनाङ्कानां लक्ष्य अनुसर्ता भारतीदलेन एककन्दुकक्षेपचक्रपूर्वमेव सुतरां लक्ष्यानुसन्धानं कृतं। श्रेयस् अय्यरेन 31 कन्दुकेषु 58 धावनाङ्काः समर्जिताः। श्रेयस् अय्यरः स्पर्धापुरुषः प्रचितः। अनेन विजयेन सहैव भारतेन श्रृङ्खलायाम् अस्याम् एकाङ्कस्य अग्रता अधिगता। प्रियाः दर्शकाः, वार्तावली इति साप्ताहिकस्य संस्कृतकार्यक्रमस्य नूतनाङ्कः प्रसारणम् अद्य रात्रौ 10:30 वादने DD News वाहिन्या विधास्यते। अस्य पुनःप्रसारणं श्वो मध्याह्ने 12:30 वादने DD News वाहिन्ये एव भविता। वार्तासंस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।